का वदति प्रार्थनाश्लोकम्? अहं वदामि। ॐ वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। गुरुब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। श्रीगुरुभ्यो नमः। धन्यवादः महोदय। अस्तु, सो एकनिमिषम् अहं शेर् करोमि। अत्र युज् धातु दिवादिगणे अपि अस्ति, रुदादिगणे अपि अस्ति, चुरादिगणे अपि अस्ति। किन्तु दिवादिगणे विल् बि युज्यते। यकार विकरण, अत्र यकार विकरण प्रत्ययः, अतः युज् योगः या योगः तिङ् प्रत्ययः ते युज्यते इति भवति रूपं। किन्तु अर्थः कः इत्यपि अत्र पश्यन्तु। किञ्चित् भेदः अस्ति, अर्थे भेदः अस्ति। अत्र दिवादिगणस्य दिवादिगणे इट् इस् टु कान्सन्ट्रेट् टु फोकस् इति अस्ति। युज् धातुः रुदादिगणे युनक्ति इति भवति। तत्र इट् इस् टु जायिन्, टु बैण्ड्, टु रेस्ट्रेन् इति अर्थः। चुरादिगणे टु रेस्ट्रेन्, टु कण्ट्रोल्, टु बैण्ड् इति अर्थः। तत्र तस्य रूपं योजति इति अपि भवति, योजयति इत्यपि भवति। अत्र चुरादिगणस्य धातुः नियोजयिष्यामि इति चुरादिगणस्य धातुः, अत्र नि इति उपसर्गः युज् योजयति इति भवति। नियोजयति लट्लकाररूपं भवति। But niyojayishyami is लिट् लकार रूपं। लिरिट् भविष्यकाल रूपं। So अत्र पश्यन्तु। What is lring rakara? Oh yeah, lrit rakara. Okay. भवती बृहत् कर्तुं शक्नोति वा? अहं बृहत् अहं न शक्नोमि. Try with my glasses. None of these things are working. I have to wait for 3 more weeks to figure out what to do with my. So अत्र ऋट् लकारे पश्यतु, योजयिष्यति इति भवति। उत्तमपुरुषे योजयिष्यामि। अतः नियोजयिष्यामि, नि अत्र उपसर्गः, युज् धातुः चुरादिगणस्य धातुः। But the अर्थः समानमेव। चुरादि अपि च रुदादि समानम् अर्थमेव। अर्थे समानमेव तत्र। बट रूपं रूपे भेदः अस्ति, अर्थे समानं भवति। महोदय, दिवादिगणस्य फार्म्स् द्रष्टुं शक्नोति वा? शक्नोषि वा? शक्नोति वा? अस्तु, युज्यते। लृट् महोदय, लृट् लकारे युज्, अत्रैव पश्यतु। You've already gone past. Past. It has gone past. Yokshate. Okay. Yokshate. धन्यवादः। अतः नियोजयिष्यामि लट्लकाररूपं
उत्तमपुरुष एकवचनं चुरादिगणस्य धातुः. And the meaning is samadho. To appoint. नियोजयिष्यामि इत्युक्ते to appoint. To appoint. To appoint. So, Samskrite? संस्कृते किं भवती पृष्टवती? न संस्कृते योज्य चुरादिगणे पर्यायपदानि पर्याय युज् धातो समानपदं किम्? युज् धातो समानपदं किं वा? अर्थः किम्? You have asked for the meaning. Artha is to join, to control. To control is for Churadigana. So, अर्थः आङ्ग्लं भाषा मध्ये लेखितुं शक्नोषि वा? किन्तु तत्र पर्यायपदं for युज् धातु. अष्टाध्यायी मध्ये अस्ति महोदय. अष्टाध्यायी वदतु भगिनि. कोशान्वेषणम् एकवारं. No, idle we can see. Yuj samadho is there, no? So, like that, if you go to the other yuj, you can see. This is yuj divadiganasya, churadiganasya dhatuh va. It is. If you go back, it shows all the three, no? So there you can see. Yeah, so, to restrain, to control iti asti. Tadanantaram samyamane is there, no? Samyanam is there. Samyamanam is there. Samyamane. To bind. Third word in that. Yuj samyamane. Samyamane. Churadihi bhayapadi sakarmaka set. So there it is given, na? Samyamane. Yeah, samyamane. Oh, that one. Okay. That is the meaning, na? So the earlier one also it says yoge samadho. So samyamane. Yeah. Okay. I did only 4 and I had doubts in 2. So I will do the rest of it. Okay. I haven't even started. Anyway. नियोजयिष्यामि तत्र धातुः चुरादिगणस्य धातुः. तत्र उपसर्गः नियोजयित्वा लिट्लकारे नियोजयिष्यामि इति उत्तमपुरुष एकवचने भवति. धन्यवादः. So केचन पदानि जानन्ति किल, केवलं धातुः इत्युक्ते तत्र अर्थः भिन्नः भवति, उपसर्ग योजयित्वा भिन्न अर्थं भवति एव. अतः तत्रापि तादृशमेव. युज् धातु यद्यपि तत्र टु रेस्ट्रेन्, टु कण्ट्रोल्, टु बैण्ड् इति अर्थः भवति, किन्तु नी इति उपसर्गः योजयित्वा टु अपॉइंट इति अर्थे भवति. कुत्र वयं पश्यामः उपसर्गयोगेन कः अर्थः इति? तत्रैव अष्टाध्यायी अपि अस्ति. अत्र उदाहरणार्थम् अत्र पश्यामः चेत् उपसर्गात् चन्द्रिका इति भवति तत्र, किन्तु केचन धातौ भवति, केचन धातौ न भवति. उपसर्गात् चन्द्रिका. No, if you go to the 3 lines that are given, Namodia, on the top right side, if you click on that, I think I saw it there. If you click on the 3 lines that are there in the top, not this one, the full frame itself. On the right hand side. Parallel to yuj. Yeah, parallel to yuj, there are 3 lines. Right? That is like a quotient. I think I saw it. If you click on that, I could see. एकनिमिषम् एकं कार्यं कुर्मः तत्र. This is what I said. So this is what I did. This is what I did. So it just came. So अत्र रूपाणि भवन्ति, किन्तु अहं न जानामि तत्र पश्यामः. No, you have to put because it's prefix. You have to put
And Yeah. that too in the front. You have put it in the second place. The Nir. first place you have to put. Here you have to put. Not there. There you have to put. Okay. So it came. It was very interesting today. I was doing this only. Ni is there. Niche. Nis Yeah, and yeah. Nis and Nir. That. So Ni Upasarga is Nis or Nir? No, that is. No, I'm asking the Prakriya. अत्र नास्ति अस्तु It just. नास्ति तत्र ओके No, I saw it was there. न भगिनि तत्र अत्र प्रक्रिया प्रयोगाः इति अस्ति किल Prakriya is there. Prayogaha is not there. प्रयोगाः इट्स् नाट् देर् प्रक्रिया अपि नास्ति एव प्रक्रिया अपि तत्र नास्ति एव Oh, I did see this afternoon. From there only I saw ni plus. I don't know where you have come. The earlier thing that you showed, there it was there. Not this one. I don't know where you. Not here. You want I don't me to think go back to the Upasarga thing here? Yeah. Here I saw. You remove this knee and put the knee here. You want me to put the... Okay. Astu. Here you have to put knee. Yeah. Then it came. Okay. So, niyojayishyami. This is how I found तत्र out. नियोजयामि एव वयं पश्यामः तत्रापि प्रयोगः नास्ति. It's not there. I don't know why, Bhagini. It's not there. Bhavati. I saw in the afternoon. Oh. I don't remember where I saw that. तत्र केवलं युच् धातोः अर्थः एव अस्ति तत्र. अस्तु भवती लिङ्क् अनन्तरं प्रेषयतु सिग्नल् मध्ये. Okay. So Mahodaya, how did you get that Upasarga issue? How did you get there? No, you had to just ekanimisham. So just go to Ashtadhyayi tatra gatva. So type any dhatu. युज् एव स्वीकुर्मः युज् धातु एव स्वीकुर्मः तदनन्तरं तत्र अस्ति किल धातु पूर्वं प्लस् इति अस्ति किल तत्र गच्छतु तत्र गत्वा तत्र भवति सर्वे उपसर्गाः किमपि तदनन्तरं डिस्प्ले रिसल्ट् इति तत्र रूपाणि भवन्ति तस्य अर्थः अस्ति चेत् तदपि भवति एव किन्तु जानामि तत्र नास्ति इत्येव अहं चिन्तयामि मधुमति महोदय अनन्तरं भवती लिङ्क् प्रेषयतु भवती धन्यवादः महोदय एकम् अपि प्रश्नः सो अर्थः निस् निर् अपि च नि उपसर्गाणाम् अर्थः भेदः वा किञ्चित् अस्ति निर्निस् मध्ये भेदः नास्ति किन्तु निर्निस् absence, right? Yeah. Absence iti, but ni upasarga is ni upasarga, it sometimes enforce that meaning. Tadrisham bhavati. Vishesha. Okay. Something like that. Yeah. Maybe I will try to send the upasarga list later. I think I have one with a few examples. Maybe I will share that doc later. Okay. Dhanyavadah, Maria. Astu. Adya पुनस्मरणं कृत्वा अग्रे सरेम. सो दशगणाः सन्ति. तत्र भ्वादिगणे तस्य विकरणप्रत्ययः अकारः. शप् इति मूलरूपं किन्तु विकरणप्रत्ययः अकारः एव अवशिष्यते. तत्र क्षम्यताम्, अत्र मुद् धातु अहं न इष्टवती. किमर्थं चेत् भ्रमः भवति आदौ, अतः
अहं पट्टि एव स्वीकृतवती so that it will be easier. अनन्तरं वयं गुणकार्यस्य विषये पश्यामः. आदौ पट् इत्येव धातु स्वीकुर्मः. Kritika Mahodaya, So, the dhatus you had shown one Excel sheet for the Vadi and I think Divadi or one. No, we had No, Tudadi. I think you did Vadi and Tudadi. Yeah, Tudadi you had given. So it is that Excel sheet has only that. For the other ganas, you have not given the dhatus. No, that it is there. No. It was in. I don't know. I may. After the class, if you can just send me the link, Mahodaya, because the one that I saw had only these two. So that's why I went to Ashtadhyayi. Otherwise, I wouldn't have gone to Ashtadhyayi. Oh. न महोदय तत्र एकनिमिषम् एक्सेल् शीट् अत्र दातवः इति अस्ति किल Yeah, in this sheet I didn't see this sheet. किन्तु अहं शेर् कृतवती तत्र सर्वे I saw both in Drive and the classroom. This sheet was there, but all the sheets were not there. It had only the first sheet was Datavaha, second was Vadi, and the third was Tudadi. Only these were there. अन्ये अपि सन्ति. अस्तु अहं पुनः एकवारं शेर् करोमि. न जानामि किमर्थम् इति. अस्तु. सो अत्र भ्वादिगणस्य विकरणप्रत्ययः अकारः पट् इति धातुः हलन्तधातुः अतः अन्ते व्यञ्जनम् अस्ति इति कारणेन हलन्तधातुः पट् योगः विकरणप्रत्ययः योगः तिङ् प्रत्ययः ति पठति इति भवति. तत्र गुणकार्यं भवति भ्वादिगणे. अदादिः तत्र किमपि विकरणप्रत्ययः नास्ति किन्तु शप् इति आदौ आसीत् तदनन्तरं तस्य लोपः भवति अतः तस्य प्रभावमपि तत्र तिष्ठति एव. यद्यपि तत्र शप् इत्यस्य लोपः भवति तथापि तस्य प्रभावं तत्र तिष्ठति अतः गुणकार्यं भवति. शप् इति अस्ति चेत् विकरणप्रत्यये मूलरूपे शप् इति अस्ति चेत् तत्र सर्वदा गुणकार्यं भवति एव. अतः अदादिगणे अपि गुणकार्यं भवति. यथा भ्वादिगणे भवति तादृशम् अदादिगणे अपि गुणकार्यं भवति. अतः शप् इति विकरणप्रत्ययः मूलरूपम् अस्ति इति स्मरन्तु. तादृशमेव अदादि अपि किन्तु अनन्तरम् अदादिगणे तस्य लोपः भवति. अतः विकरणप्रत्ययः किमपि नास्ति अदादिगणे केवलं धातुः तिङ् प्रत्ययः योजनीयम्. अतः अस्योगः ति अस्ति. जुहोत्यादिः तत्रापि शप् इति विकरणप्रत्ययः आसीत् तदनन्तरं तस्य लोपः भवति किन्तु तत्र द्वित्वं भवति. तस्मिन् विषये अद्य वयं पठिष्यामः. किञ्चित् समयानन्तरं वयं पठिष्यामः. तत्र दा इति धातुः तस्य द्वित्वं भवति इति कारणेन ददा इति भवति. अतः सो डब्लिङ्ग् आफ् द धातु दट्स् वाट् हेपन्स् इन् जुहोत्यादि. द्वित्वम् इत्युक्ते डब्लिङ्ग्. अतः ददा तत्रापि विकरणप्रत्ययः किमपि नास्ति इति कारणेन केवलं तिङ् प्रत्ययः योजनीयम्. अतः ददाति इति भवति. सो तत्र शप् प्रत्ययस्य प्रभावः भवति वा गुणकार्यं भवति वा? तत्रापि भवति. जुहोत्यादिगणे अपि भवति. अस्तु. यथा अदादिगणे भवति तथा जुहोत्यादिगणे अपि भवति. सो गुणकार्यं भ्वादि अदादि जुहोत्यादि चुरादि गणानां भवति. आम् तनादिगणे अपि भवति. अस्तु तनादिगणे अपि. दिवादिगणे श्यन् इति मूलरूपं विकरणप्रत्ययस्य तत्र केवलं यकारः अवशिष्यते. अतः धातुः विकरणप्रत्ययः यकारः तदनन्तरं तिङ् प्रत्ययं योजयित्वा कुप्यति इति भवति. तत्र किमपि गुणकार्यं न भवति. अतः एव कु इत्येव तत्र अस्ति. नो चेत् गुणकार्यं भवति चेत् को इत्येव भवति.
किन्तु दिवादिगणे गुणकार्यं नास्ति, तत्र शप् नास्ति, श्यन् इत्येव अस्ति मूलरूपम्। निच् प्रत्ययस्य योजनेन गुणकार्यं देन् भवति। आम् आम्, कोपयति इति परिमाणं। शुरादिगणे, किन्तु वयम् इदानीं दिवादिगणे बेबी स्टेप्स्। बट् कुप् धातुः दिवादिगणस्य धातुः एव, बट् निच् प्रयोगस्य समये प्रयोगे कोपयति खलु? So that is निच् प्रत्ययस्य प्रभावं तत्र। आम् आम्, निच् प्रत्ययस्य प्रभावम्। दिवादिगणे शप् इति विकरणप्रत्ययः मूलरूपं नास्ति, श्यन् इति एव अस्ति, तत्र गुणकार्यं नास्ति, केवलं धातुः योगः विकरणप्रत्ययः योगः तिङ् प्रत्ययः। स्वादिगणे श्नु, तत्र विकरणप्रत्ययस्य गुणकार्यं भवति, तत्र श्नु इति मूलरूपम्, अतः तत्रापि गुणकार्यं न भवति एव, शप् नास्ति, श्नु इत्येव अस्ति, अतः गुणकार्यं न भवति स्वादिगणे, किन्तु विकरणप्रत्यये भवति गुणकार्यं, धातौ न भवति, विकरणप्रत्यये गुणकार्यं भवति, अतः एव नु नो इति भवति। किन्तु सर्वेषु धातुषु एतादृशं न भवति, तदपि वयं दृष्टवन्तः, गतसप्ताहे वयं दृष्टवन्तः, कुत्र नु नो इति भवति, कुत्र न भवति इति वयं दृष्टवन्तः। अतः सामान्यतया विकरणप्रत्ययः स्वादिगणस्य इत्युक्ते नु एव तस्य विकरणप्रत्ययः। किमपि प्रश्नः अस्ति वा भगिनी? न, प्रश्नः नास्ति। सो हलन्त धातु वा तत्र समये भेदः अस्ति, तत्रैव भेदः भवति। अतः स्वादिगणस्य विकरणप्रत्ययः इत्युक्ते नु एव तस्य विकरणप्रत्ययः, किन्तु केषुचित् धातुषु तत्र नु नो इति भवति, तत्र शक् इति धातौ अपि तादृशं नु नो इत्येव भवति, अतः शक् नोति, तत्र धातुः योगः विकरणप्रत्ययः योगः तिङ् प्रत्ययः। तुदादिगणे शकारः, तत्रापि शप् इति विकरणप्रत्यय मूलरूपं नास्ति, शकारः एव अस्ति इति कारणेन तत्रापि गुणकार्यं न भवति, किन्तु यथा वादिगणस्य विकरणप्रत्ययः अकारः, तादृशं तुदादिगणस्य विकरणप्रत्ययः अपि अकारः एव। कुत्र भेदः भवति इत्युक्ते वादिगणे गुणकार्यं भवति, तुदादिगणे गुणकार्यं न भवति। किमर्थं चेत् वादिगणे शप् इति मूलरूपं विकरणप्रत्ययः अस्ति, तुदादिगणे केवलं शकारः अस्ति, शप् इति नास्ति, अतः गुणकार्यं न भवति। सो तत्र इत्संज्ञा पकारः वादिगणस्य शप् प्रत्ययस्य, सो इट्स् अ फंक्शन ऑफ दैट। आम्, सत्यं। So ita samnya has some effect. Okay. तुदादिगणे अतः विकरणप्रत्ययः अकारः, तत्र नुद् नोदिति न भवति, गुणकार्यं नास्ति इति कारणेन नुद् एव तिष्ठति, नुद् योगः अयोगः ति नुदति। रुदादि, तत्रापि श्नम् इति अस्ति, अत्र शप् नास्ति, अतः गुणकार्यं न भवति रुदादिगणे अपि। तत्र नकारस्य आगमः भवति, अन्येषु गणेषु विकरणप्रत्ययः धातोः अनन्तरं भवति, किन्तु रुदादिगणे धातौ मध्ये इत्युक्ते अन्तिमस्वरस्य अनन्तरम्, अन्तिमस्वरात् अनन्तरं नकारस्य आगमः भवति। तत्र चिद् इति धातुः, तत्र चकारः अस्ति, इकारः अस्ति, दकारः अस्ति, इकारः एव एकः एव अच्वर्णः अस्ति तत्र, तस्मात् अनन्तरम् एव नकारस्य आगमः भवति, अतः चिद् चिनद् इति भवति।
तत्र सन्धिकार्यं भवति तदनन्तरं चिनत्ति इति भवति चिनद् योगः ति चिनत्ति इति भवति सन्धिकारणेन चत्वसन्धिः तदनन्तरं तनादिगणस्य विकरणप्रत्ययः केवलम् उ तत्र शप् इति नास्ति किन्तु तनादिगणः किञ्चित् भिन्नः विषयः तत्र अहं न प्रविशामि किन्तु जानन्तु तनादिगणे अपि गुणकार्यं भवति इति यथा भ्वादिगणे अदादिगणे जुहोत्यादिगणे भवति तादृशं तनादिगणे अपि गुणकार्यं भवति किन्तु तनादिगणे गुणकार्यं धातोः स्थाने भवति और प्रत्ययस्य स्थाने भवति विकरणप्रत्ययस्य स्थाने एव भवति ओके सो विकरणप्रत्ययस्य स्थाने तत्र लाइक स्वादिगण एव लाइक स्वादिगण प्रत्ययस्य स्थाने गुणकार्यं वयम् इदानीं मास्तु भगिनि वयं यदा तनादिगणस्य विषये अभ्यासं कुर्मः तस्मिन् समये स्पष्टं भवति किन्तु इदानीं उकारस्य स्थाने तत्र विकरणप्रत्ययस्य गुणकार्यं भवति यथा स्वादिगणे विकरणप्रत्ययस्य गुणकार्यं भवति तादृशं तनादिगणे अपि विकरणप्रत्ययस्य गुणकार्यं भवति तनादिगणे तत्र तृन् इति धातुः उकारः ओकारः तत्रापि यथा स्वादिगणे केषुचित् धातुषु नु नो इति भवति तादृशं तनादिगणे अपि केषुचित् धातुषु उ ओ इति भवति तृन् इति धातुः तत्र ओ उ स्थाने ओ भवति विकरणप्रत्ययस्य गुणकार्येण अतः तिङ् प्रत्ययः तदनन्तरं योजयित्वा तत्र तृणोति इति भवति क्रयादिः तत्र श्ना तत्र शप् नास्ति यत्र यत्र शप् अस्ति तत्र सर्वत्र गुणकार्यं भवति एव किन्तु अदादिगणे जुहोत्यादिगणे शप् इत्यस्य लोपः भवति किन्तु तस्य प्रभावम् अस्ति एव अतः एव तत्र गुणकार्यं भवति क्रयादिगणस्य मूलरूपं विकरणप्रत्ययः श्ना अतः तत्रापि शप् नास्ति इति कारणेन गुणकार्यं न भवति केवलं न इति अवशिष्यते अश् इति धातुः न योजयित्वा तिङ् प्रत्ययः योजयित्वा अश्नाति चुरादिगणे गुणकार्यं भवति तत्र शप् अस्ति तत्र मूलरूपे शप् अस्ति अतः तत्रापि गुणकार्यं भवति चुरादिगणे कत् इति धातुः कत् तस्य विकरणप्रत्ययः निच् शप् योजयित्वा अय इति प्राप्नुवन्ति वयं तस्मिन् विषये अपि पूर्वं दृष्टवन्तः कथम् अत्र अय इति विकरणप्रत्ययः भवति इति अय इति विकरणप्रत्ययः योजयित्वा तिङ् प्रत्ययः योजयित्वा कथयति इति भवति अतः गुणकार्यं तत्र भ्वादिगणे अदादिगणे जुहोत्यादिगणे तदनन्तरं तनादि चुरादि एतेषु गणेषु गुणकार्यं भवति किमपि संशयः अस्ति वा वयम् अभ्यासं कुर्मः तस्मिन् समये वदतु भगिनि गुणकार्यं वा अस्तु अत्र शप् इति विकरणप्रत्ययस्य मूलरूपं तत्र भ्वादिगणे अदादिगणे जुहोत्यादिगणे चुरादिगणे शप् इति दृश्यते विकरणप्रत्ययस्य मूलरूपे अतः तेषु सर्वेषु गुणकार्यं भवति सर्वेषु गुणकार्यं धातोः गुणकार्यं भवति न प्रत्ययस्य सर्वदा गुणकार्यम् इत्युक्ते आदौ धातोः विषये एव वयं स्मर्तव्यं विकरणप्रत्ययः इट्स् लैक् अ डिफरेंट केस् सामान्यतया धातोः विषये एव गुणकार्यं भवति अतः यदा अहं वदामि गुणकार्यं भवति इत्युक्ते तत्र धातोः विषये एव आम् आम् अतः भ्वादिगणे अदादिगणे जुहोत्यादि चुरादिगणे तनादिगणे अपि धातौ गुणकार्यं भवति किन्तु
अत्र स्वादिगणे तनादिगणे विकरणप्रत्ययस्य गुणकार्यं भवति। तत्रापि स्वादिगणे तनादिगणे सर्वेषु धातुषु विकरणप्रत्ययस्य गुणकार्यं न भवति, केषुचित् धातुषु भवति, केषुचित् धातुषु न भवति। स्पष्टं वा? किमपि संशयः अस्ति वा? वयं यदा अभ्यासं कुर्मः तस्मिन् समये स्पष्टं भवति, चिन्ता मास्तु। किन्तु अत्र शप् इत्यस्य कारणेन एव तत्र गुणकार्यं भवति एतेषु गणेषु। अस्तु, सो यू कैन रिमेम्बर इट ईजिली लाइक दिस भगिनी। प्रथमः गणः अन्तिमगणः तत्र गुणकार्यं भवति वादिगणे चुरादिगणे। तदनन्तरं वयं तत् सेकेंड एंड थर्ड इट्स अ स्पेशल केस, तत्र विकरणप्रत्ययः नास्ति किन्तु तथापि तत्र गुणकार्यं भवति। अदादिः जुहोत्यादिगणे भवति एव। तनादिगणः इट्स अ स्पेशल गणः, तत्र उ इति अस्ति, शप् नास्ति किन्तु तत्रापि गुणकार्यं भवति इति स्मरन्तु। अतः वादिगणे द फर्स्ट 3 गणास् विल हैव द गुणकार्य, वादि अदादि जुहोत्यादिगणाः। तदनन्तरम् अन्तिमगणः चुरादिगणः, तत्रापि गुणकार्यं भवति। सो 1 2 3 and 10। तदनन्तरं तनादि, अहम् अत्र शप् इति विकरणप्रत्ययः एतेषु गणेषु अस्ति इति कारणेन ऐ ग्रूप्ड इट इन्टु वन थिंग। अतः एव वादि अदादि जुहोत्यादि चुरादि एतेषु सर्वेषु गणेषु शप् इति मूलरूपं, विकरणप्रत्ययस्य मूलरूपं शप् इति अस्ति। तनादिगणे शप् नास्ति किन्तु तत्रापि गुणकार्यं भवति, उ एव तस्य विकरणप्रत्ययः। स्पष्टं वा? किमपि संशयः अस्ति वा? अस्ति चेत् पृच्छन्तु। अस्तु, सो तत्र दशगणेषु तत्र अदन्ताः गणाः इति अस्ति, अनदन्तगणाः इति अस्ति। सो अगेन वी हैव टू स्प्लिट इट इन्टु 2 ग्रुप्स्। तत्र अदन्ताः गणाः इत्युक्ते तत्र तिङ् प्रत्ययः योजयित्वा अन्ते अ इत्येव श्रूयते। अत्र उदाहरणार्थं वादिगणे दिवादि तुदादि चुरादि 1 4 6 10। ओके, तत्रापि यू अगेन प्लीज कैटेगराइज इन्टु 2 ग्रुप्स for you to remember it easily. So 1 6 one group, वादि दुदादि एकः गणः, दिवादि चुरादि 4 and 10 another group. Okay, किन्तु ये चत्वारः अपि अदन्ताः गणाः एव। किमर्थम् इत्युक्ते तत्र पश्यतु, पट् इति धातुः वादिगणस्य धातुः, अकारः विकरणप्रत्ययः योजयित्वा पट इति अकारः एव अन्ते श्रूयते। तादृशं दिवादिगणे कुप् यकारः तस्य विकरणप्रत्ययः योजयित्वा कुप्य, तत्रापि अन्ते अकारः श्रूयते। तुदादिगणस्य धातुः नुद्, तस्य विकरणप्रत्ययः अपि अकारः एव, तत्र नुद अकारः अन्ते श्रूयते। चुरादिगणस्य धातुः कत्, अय इति योजयित्वा कथय इति भवति, तत्रापि अकारः अन्ते श्रूयते। अतः पट कुप्य नुद कथय सर्वेषु धातुषु अन्ते तिङ् प्रत्ययः योजयित्वा, तत् तिङ्स् नास्ति, क्षम्यतां, विकरणप्रत्ययः योजयित्वा अ इति श्रूयते। अतः एव अदन्ताः गणाः। द्वितीयगणसमूहः, अन्ये सर्वे गणाः अपि द्वितीयगणसमूहः, अनदन्ताः गणाः। तत्र अकारः न श्रूयते अन्ते, विकरणप्रत्ययः योजयित्वा अन्ते अकारः न श्रूयते। अतः एव अनदन्ताः गणाः ते सर्वे अपि। किमपि संशयः अस्ति वा? न महोदय। अस्तु, अदन्ताः गणाः तत्र प्रथमगण वी विल जस्ट डिवाइड इन्टु 2। सो वादि तुदादि एकः गणः भवति। तत्र विकरणप्रत्ययः द्वयोः गणयोः अपि तत्र अकारः एव विकरणप्रत्ययः, किन्तु कुत्र भेदः भवति? वादिगणे शप् इति विकरणप्रत्ययस्य मूलरूपम् अस्ति, तुदादिगणे शकारः एव अस्ति, शप् नास्ति। अतः शप् तत्र अस्ति इति कारणेन गुणकार्यं वादिगणे भवति।
तुदादिगणे गुणकार्यं न भवति। अत्र बादिगणे आकारान्तधातौ धात्वादेशः भवति। पा इति धातुः अस्ति चेत् तस्मिन् स्थाने पिब इति आदेशः भवति। अतः पा धातुः पिबति, not it is not पाति or anything else. पा स्थाने पिब इति आदेशः भवति, अतः पिबति। तादृशं घ्रा इति धातुः अस्ति चेत् तस्मिन् स्थाने जिग्र इति आदेशः भवति, अतः एव जिग्रति। तादृशं ये सर्वे अजन्ताः धातवः। पा आकारान्त धातौ धात्वादेशः भवति, अतः पा पिबति। नि तत्र ईकारान्तः अस्ति, तत्र आदौ गुणकार्यं भवति, तदनन्तरं सन्धिकार्यमपि भवति, अतः एव नि धातुः नयति इति भवति। तादृशमेव भू धातौ अपि तत्र गुणकार्यमपि भवति, एचो यवायवः इति सन्धिकार्यमपि भवति, अतः एव भवति। किन्तु ऋकारान्त धातौ तत्र केवलं गुणकार्यं भवति, सन्धिकार्यस्य अवकाशः एव नास्ति, अतः एव तृ स्थाने अर् इति आदेशः भवति, तदनन्तरं तिङ् प्रत्ययः विकरणप्रत्ययः सर्वं योजयित्वा तरति इति भवति। अतः स्मरन्तु अत्र अजन्तधातौ केवलं इकार ईकार उकार ऊकार तत्र एव गुणकार्यमपि भवति, सन्धिकार्यमपि भवति। If it is just ऋकार and ऋकार, तत्र केवलं गुणकार्यमेव भवति, सन्धिकार्यस्य अवकाशः एव नास्ति। There is no chance for the सन्धिकार्य to happen. So अतः एव तृ तरति। यथा नी नयति तादृशं जि जयति, भू भवति तादृशं श्रु स्रवति। अतः if it is इकारान्त or ईकारान्त, you will hear yati at the end. अन्ते यति इति भवति। If it is ukara or ukaranta, ante vati iti bhavati. If it is rikara or rikaranta, ante rati iti bhavati. If you do the abhyasa by lekana abhyasa, you will understand that pattern and you will be able to remember it better. Astu. Tatra hve gai iti dhatuhu api asti, ekarantah aikarantah dhatuhu. Tatra kevalam sandhikaryam bhavati. गुणकार्यं नास्ति एव। गुणकार्यं सर्वदा इ उ ऋ तेषु एव भवति। अत्र ए ऐ इति अस्ति, तत्र गुणकार्यं न भवति एव, किन्तु तत्र सन्धिकार्यं भवति। अतः एव ह्वे ह्वयति, गै गायति इति अस्ति। अत्र एक्सेल् शीट् मध्ये दर्शयामि, एकनिमिषम्। अत्र बादिगणस्य अजन्तधातौ अत्र गै इति धातुः अस्ति, दृश्यते वा? किञ्चित् जूम् इन् करोमि, प्रोबब्लि दृश्यते महोदय। मेबि दृश्यते वा? अस्तु, एकनिमिषम्। अत्र पश्यतु, अत्र गै इति अस्ति। गै इति धातुः दिस् कमेण्ट् अस्तु, क्षम्यताम्। गै इति अस्ति, तदनन्तरं विकरणप्रत्ययः अकारः, तिङ् प्रत्ययः ति इति अस्ति। गै इति एव वयं इग् गकारः योगः ऐ इति छेदनं कुर्मः, तदनन्तरम् अकारः ति। अत्र ऐ स्थाने आ इति आदेशः भवति, एचो यवायवः इति सन्धिकारणेन ऐ योगः आ इति अस्ति अत्र, अतः ऐ स्थाने आ इति आदेशः भवति, अतः एव गायति इति भवति। गै धातुः गायति इति भवति। किमर्थं भवति चेत् सन्धिकारणेन। अतः यजन्तधातवः अस्ति चेत् तत्र केवलं सन्धिकार्यमेव भवति, गुणकार्यं न भवति। सर्वदा गुणकार्यं इ उ ऋ एतेषु
स्वरेषु एव भवति सर्वदा, स्मरन्तु। अतः एव ह्वे ह्वयति इति भवति, गै गायति इति भवति। अत्र हलन्तधातौ अकारोपदः, अकारोपदः इत्युक्ते अन्तिमवर्णात् पूर्वं यः वर्णः अस्ति सः एव उपधावर्णः, तत्र अकारः अस्ति उपधावर्णः, अतः अकारोपदः। तत्र पट् इति धातुः, तत्र किमपि विशिष्टकार्यम् इति नास्ति एव, तत्र अकारः एव अस्ति उपधावर्णः इति कारणेन तत्र गुणकार्यं न भवति, केवलम् अत्र योजनीयं। पट् धातुः विकरणप्रत्ययः अकारः, ति योजयित्वा पठति, तादृशमेव अन्येषु धातुषु अपि। अट् अटति, नम् नमति, त्यज् त्यजति, ज्वल् ज्वलति, एतेषु सर्वेषु धातुषु उपधावर्णः अकारः अस्ति। तादृशम् अत्र आकारान्तः अपि उपधावर्णः भवति चेत् किमपि विशिष्टकार्यं नास्ति, केवलं विकरणप्रत्ययः तिङ्प्रत्ययः योजनीयम्। अत्र किट्, तत्र गुणकार्यं भवति। इ ऊर् उपधावर्णः अस्ति चेत् तत्र गुणकार्यं भवति, अतः एव कि के इति भवति, पि पे इति भवति। ईकारान्तधातौ किमपि न भवति, अतः अत्र पश्यतु, यद्यपि वर्णः तत्र डार्क् ग्रीन् अस्ति, ते सर्वे गुणकार्यं भवति इति अर्थः तेषु धातुषु। अन्ये सर्वे केवलं योजनीयं, तत्र किमपि विशिष्टकार्यं नास्ति, केवलं विकरणप्रत्ययः। क्रीड् धातौ अपि तादृशमेव, विकरणप्रत्ययः अकारः, तिङ्प्रत्ययः ति योजयित्वा क्रीडति इति भवति। जीवपि तादृशमेव। मुद्, तत्रापि गुणकार्यं भवति, उकारः अस्ति उपधावर्णः, अतः मुद् मु मो इति भवति। तादृशमेव शुभ शु शो इति भवति। अतः ह्रस्व इकारः, ह्रस्व उकारः, ह्रस्व ऋकारः उपधावर्णः अस्ति चेत् तत्र गुणकार्यं भवति हलन्तधातौ। अजन्तधातौ अत्र अन्ते इकारः वा ईकारः वा उकारः वा ऊकारः वा ऋकारः वा ऋकारः वा, ते सर्वेषु गुणकार्यं भवति। तत्र एव अजन्तधातौ हलन्तधातौ भेदः। केवलं ह्रस्ववर्णः भवति, उपधावर्णः ह्रस्ववर्णः एव, तेषु एव तेषु धातुषु एव गुणकार्यं भवति हलन्तधातौ। किन्तु अजन्तधातौ अन्ते दीर्घः ह्रस्व इकारः, ह्रस्व उकारः, दीर्घ उकारः, ह्रस्व ऋकारः, दीर्घ ऋकारः, तेषु सर्वेषु अपि गुणकार्यं भवति अन्तिमवर्णे अजन्तधातौ। अतः तत्र पश्यतु, कु इति दीर्घः, उपधावर्णः दीर्घः अस्ति, अतः तत्र गुणकार्यं नास्ति, अतः एव कूज् योगः अयोगहति कूजति। तादृशमेव धूप् योगः अयोगहति धूपति। कृष्, तत् ऋकारः ह्रस्व ऋकारः अस्ति, अतः गुणकार्यं भवति, अर् इति आदेशः भवति, अतः एव कृष् कर्षति, गृज् गर्जति इति भवति। ये सर्वे एजन्तधातवः, एद्, तत्र किमपि न भवति, केवलं गुणकार्यं इ ऊर् गुणवर्णेषु एव भवति। तत्र यथा पट् इति धातु केवलं पठति, खाद् इति धातु खादति, क्रीड् क्रीडति, कूज् कूजति, तादृशमेव तत्रापि। एद् इत्युक्ते केवलं विकरणप्रत्ययः तिङ्प्रत्ययः योजयतु, एदते, वेप् वेपते, प्रैन् प्रैणति, पैन् पैनति, प्रैन् प्रैणति, लोक् लोकते, लोच् लोचते, किमपि तत्र गुणकार्यं नास्ति एव, तत्र केवलं इ ऊरु इति स्मरन्तु। आकारान्तधातवः, अन्ये धातवः ये सर्वे, ग्रा जिग्रति, द्मा दमति, यथा पा पिबति, तादृशं येषुचित् धातुषु किं भवति इत्युक्ते आकारान्तः अस्ति, अतः धात्वादेशः भवति। श्रु
किञ्चित् भिन्नकार्यं भवति, अतः एव शृणोति इति भवति। तत्र किमपि अन्यानि सोपानानि सन्ति, किन्तु जानन्तु श्रु इति विशिष्टधातवः, तत्र विशिष्टकार्यं भवति, अतः श्रु धातुः शृणोति इति भवति। सामान्यतया अत्र पश्यतु, भू धातुः इत्युक्ते भवति इति भवति, श्रु इत्युक्ते स्रवति इति भवति, श्रु स्रवति, किन्तु श्रु शृणोति, इट्स् नाट् श्रवति, तत्र किमपि अन्यत् कार्यं भवति, अतः अन्यत् सूत्रमस्ति, अतः एव श्रु शृणोति इति भवति। अतः विशिष्टधातुः श्रु धातुः। किमपि संशयः अस्ति वा अस्मिन् स्लैड् मध्ये? किमपि संशयः अस्ति चेत् पृच्छन्तु। सो वादिगणे गुणकार्यं भवति, तदेव विषयः। अत्र अन्ये धातवः अपि सन्ति। रुक्मिणी भगिनी भवती पृष्टवती किल, ईक्ष् धातुः गतसप्ताहे, तादृशम् अन्ये धातवः अपि सन्ति, किन्तु तत्र उपधावर्णः एतावता वयं किं दृष्टवन्तः, उपधावर्णः अकारः भवति, नो चेत् आकारः भवति, इकारः, ईकारः, उकारः, ऊकारः, एतादृशम् एव वयं केवलं स्वरवर्णाः एव दृष्टवन्तः उपधावर्णः। किन्तु तत्र हलन्तवर्णः अपि उपधावर्णः भवति। अत्र किमपि कार्यमिति न भवति, गुणकार्यं न भवति एव, गुणकार्यं केवलं स्वरेषु एव भवति उपधावर्णः, किन्तु तत्र उपधावर्णः हलन्तवर्णः, अतः किमपि कार्यं नास्ति, केवलं तत्रापि विकरणप्रत्ययः तिङ् प्रत्ययः योजनीयं, तावदेव। अत्र ईक्षति धातुः विकरणप्रत्ययः अकारः, आत्मनेपदी रूप धातुः, अतः एव ते योजयित्वा ईक्षते इति भवति। तादृशं भक्ष् भक्षति, रक्ष् रक्षति, शिक्ष् शिक्षते, भिक्ष् भिक्षते। अन्ये अपि सन्ति, बुक् बुखति, स्पर्ध स्पर्धते, कूर्द कूर्दते, ये सर्वे अपि अत्र पश्यन्तु, उपधावर्णः, तत्र ककारः अस्ति, तत्र रेपः अस्ति, तत्रापि रेपः, अतः उपधावर्णः एतेषु सर्वेषु धातुषु हलन्तवर्णः एव, तत्र केवलं विकरणप्रत्ययः तिङ् प्रत्ययः योजनीयं, किमपि अन्यत् कार्यं नास्ति। ये सर्वे किञ्चित् प्रसिद्धधातवः, अतः अहं चिन्तितवती तदपि दर्शयामि इति। अनन्तरं तुदादिगणः। तुदादिगणः मूलरूपं, विकरणप्रत्ययस्य मूलरूपं शकारः, अतः गुणकार्यं न भवति, शप् नास्ति, शकारः एव अस्ति तत्र, अतः गुणकार्यं न भवति। तत्र इकारान्त धातुः, इकारान्त, उकारान्त, ऊकारान्त, ये सर्वे सन्ति, तत्र केवलं विकरणप्रत्ययः तिङ् प्रत्ययः योजनीयं, तावदेव, किमपि विशिष्टकार्यम् इति नास्ति। किन्तु अत्र पश्यतु, अत्र प्र इति धातुः प्रियते इति भवति, तादृशं नु इति धातुः नुवति इति भवति, तत्र किमपि अन्यत् सूत्रमस्ति, तस्मिन् कारणेन एव तुदादिगणे इकारान्तः अपि ईकारान्त उकारान्त सर्वेषु धातुषु रूपं किञ्चित् भिन्नरूपाणि एव भवन्ति। रि रियति इति भवति, किमर्थं चेत् तत्र किमपि अन्यत् सूत्रम् अस्ति, अन्यत् कार्यं भवति, तादृशमेव गु गुवति, नु नुवति, किन्तु ये सर्वे प्रसिद्धधातवः नास्ति इति कारणेन चिन्ता मास्तु, केवलं जानन्तु तत्र किमपि अन्यत् सूत्रेण तादृशं रूपाणि सिद्ध्यन्ति इति। एतदेव मुख्यधातवः। लज् लजते, त्वच् त्वचपि न, क्षिप् क्षिपति, तत्र गुणकार्यं न भवति। वादिगणे गुणकार्यं भवति, तुदादिगणे गुणकार्यं न भवति, केवलं तत्र धातुः विकरणप्रत्ययः तिङ् प्रत्ययः, क्षिप् योगः अयोगः ति क्षिपति, लिक् योगः अयोगः ति लिखति, तादृशं ये सर्वे धातवः अपि तादृशमेव।
विशति, तुदति, नुदति, त्रुटति सर्वे अपि तादृशमेव। तृप् तत्र तर्प् इति न भवति, तत्र गुणकार्यं नास्ति। सृज् सृजति एव, स्पृश् स्पृशति एव। तत् एतेषु सर्वेषु अपि गुणकार्यं न भवति इति कारणेन केवलं तत्र धातु स्वीकृत्य विकरणप्रत्ययः तिङ् प्रत्ययः योजनीयं, तावदेव। अत्र प्रच् इति धातुः पृच्छति इति भवति, यथा श्रु इति धातुः शृणोति इति भवति, तादृशं प्रच् इति धातुः पृच्छति इति किमपि अन्यत् सूत्रेण भवति जानन्तु। तत् धातुः प्रच् किन्तु रूपं पृच्छति इति स्मरन्तु। अतः तुदादिगणे गुणकार्यं नास्ति। सर्वे प्रसिद्धधातवः केवलं विकरणप्रत्यय तिङ् प्रत्ययः एव तत्र योजनीयं, किमपि अन्यत् कार्यं नास्ति। दिवादिगणे अपि तादृशम् एव। अत्र यकारः तस्य विकरणप्रत्ययः, अतः केवलं धातुः योगः विकरणप्रत्ययः योगः तिङ् प्रत्ययः। अतः नृत् योगः य योगः ति नृत्यति। तादृशं किद् धातुः अपि किद् योगः य योगः ते, आत्मनेपदी रूपम् इति कारणेन ते, किद्यते विद्यते, एतादृशमेव भवति। तत्र किमपि अन्यत् कार्यं नास्ति एव। किन्तु केचन विशेषधातवः सन्ति दिवादिगणे, यथा दिव् इति धातुः। अत्र हलन्तधातौ अन्ते वकारः भवति चेत् तेषां दीर्घः भवति, दी इत्यस्य दीर्घं भवति, अतः दी दी इति भवति। सिव् सीव् इति भवति, ष्टिव् ष्टीव् इति भवति। सूत्रमस्ति, तस्मिन् विषये अपि वयं दृष्टवन्तः पूर्वं कथं भवति। तत्र सूत्रमस्ति, यदा वकारः नो चेत् रेपः धातोः अन्ते अस्ति चेत् तेषु धातुषु प्रथम वर्णस्य दीर्घं भवति इति, सिलबल प्रथमाक्षरस्य दीर्घं भवति, अतः दी बिकम्स दी, सी बिकम्स सी, स्टिव् ष्टी ष्टी इति भवति। तदनन्तरं विकरणप्रत्ययः तिङ् प्रत्ययः योजनीयं, तावदेव। जृ अपि विशेषधातवः, तस्मिन् विषये अपि वयं दृष्टवन्तः। तत्र इर् आदेशः भवति, तदनन्तरं तत्रापि दीर्घं भवति, केचनानि सोपानानि तत्र सन्ति। शो ओकारान्त धातौ ओकारस्य लोपः भवति, अतः शो केवलम् इष् एव अवशिष्यते। तदनन्तरं विकरणप्रत्ययः यकारः तिङ् प्रत्ययः ति योजित्वा श्यति, तादृशं शो ओकारस्य लोपः भवति, इच् एव अवशिष्यते, अतः च्यति, सो स्यति, दो द्यति। ओकारान्त धातौ दिवादिगणे ओकारस्य लोपः भवति। तादृशं वकारः रेपः अन्ते अस्ति चेत् तत्र तेषां दीर्घं भवति। दिवादिगणे गुणकार्यं नास्ति, किन्तु एतादृशं किञ्चित् विशिष्टधातवः सन्ति। किन्तु प्रसिद्धधातौ किमपि कार्यं नास्ति। ये सर्वे प्रसिद्धधातवः, तेषु किमपि विशिष्टकार्यं नास्ति। चुरादिगणे तत्र गुणकार्यं भवति, अतः अत्र चुर् इति धातुः चु चो इति भवति। चुर् चोरयति, तुल् तोलयति, दुल् दोलयति। अत्र केवलम् अयति इति योजनीयम्। अय इति विकरणप्रत्ययः, ति इति तिङ् प्रत्ययः, तत्र गुणकार्यं भवति इति कारणेन चु चो तु तो दु दो इति भवति। तदनन्तरं तत्र उपधावर्णः अकारः अस्ति चेत् तस्य वृद्धिः भवति, अतः अकारः आकारः इति भवति चुरादिगणे। अन्येषु गणेषु अपि उपधावर्णः अकारः भवति एव, किन्तु तेषां वृद्धिकार्यं न भवति। अन्येषु गणेषु केवलं चुरादिगणे अकारस्य वृद्धिः भवति, अतः अकारः
आकारः इति भवति। क्षल् क्षाल्, तड् ताड्, पल् पाल् इति भवति। तदनन्तरम् अयति योजयित्वा क्षल् क्षालयति, तड् ताडयति, पल् पालयति इति भवति। अतः एषः मुख्यः भेदः। अन्येषु गणेषु उपधावर्णः अकारः अस्ति चेत् किमपि वृद्धिकार्यं गुणकार्यं किमपि न भवति एव, किन्तु चुरादिगणे उपधावर्णः अकारः अस्ति चेत् तेषां वृद्धिकार्यं भवति। ये सर्वे अकारान्तदातवः, अकारान्तदातवः अन्येषु गणेषु नास्ति, केवलं चुरादिगणे एव अस्ति। अत्रापि कत् इति कत् इति भवति, तदनन्तरम् अयति योजनीयम्, अतः कथयति इति भवति। किन्तु ये सर्वे अपि अकारान्तदातवः, एतेषु सर्वेषु अपि रूपाणि एतादृशं भवति, किमपि अन्यत् कार्यं विशिष्टकार्यम् इति नास्ति। ऊकारान्तधातौ प्रसिद्धधातुः पूज् इत्येव, अतः तदेव अहं स्वीकृतवती, अन्ये धातवः किमपि न स्वीकृतवती। पूज् इति धातुः चुरादिगणस्य धातुः, तत्रापि अयति योजयित्वा पूजयति इति भवति। तदनन्तरं मृज् धातुः, अत्र ऋकारस्य स्थाने अर् एव आदेशः भवति गुणकार्यं भवति चेत्, अतः मर्जयति इत्येव भवितव्यं, किन्तु तत्रापि किमपि विशिष्टसूत्रम् अस्ति इति कारणेन मृज् मार्ज् इति भवति, अतः मृज् धातुः मार्जयति। एकनिमिषम् अहं दर्शयामि। अन्येषु धातुषु अत्र ऋकारान्तः अस्ति चेत् तत्र अर् एव भवति, किन्तु केवलं मृज् धातौ तत्र आर् इति भवति, मार्जयति इति भवति चुरादिगणे। महोदय, चुरादिगण धातोः विषये, धातूनां विषये, if the prathama varnah hrasva akarah asti chet, that vriddhi karyam bhavati. Right? So when mrij dhatuhu, because of the mr becomes ar, then the akarah asti, it becomes mar. Right? So then that there is vriddhi for that a. न तादृशं नास्ति। अत्र सोपानानि सन्ति किल, धातौ एव तादृशम् अकारोपदः अस्ति चेत् वृद्धिकार्यं भवति। अत्र मृज् धातौ ऋकारः एव अस्ति किल। Yeah, but then it becomes mar, right? Mr, the mr becomes ar, right? The rikaraha becomes ar, right? The rikaraha ar gunakaryasya karanena bhavati. But then tatra there is the ar has the hrasva akaraha. No. See, once you started the process, tadanantaram tadrisham. No. Kevalam dhatau akaropadah asti chet tatreva vriddhikaryam bhavati. Okay. After performing a step, if you derive a dhatu like that, then you can't apply the rule on that. Na tadrisham nasti. Madhye na bhavati. Okay. अत्र मृज् धातुः मार्ज् इति अत्र अन्यत् सूत्रम् अस्ति इति कारणेन एव मृज् मार्ज् इति भवति, मर्ज् इति न भवति। अतः विशिष्टधातुः, चुरादिगणे मृज् धातुः विशिष्टधातुः। अत्र अन्ये धातौ तादृशं न भवति। तदेव अहं दर्शयितुम् अजन्तदातवः अस्ति। किमर्थं हलन्तदातवे अत्र एकनिमिषम्। I think I have one more Excel sheet. अस्तु, चिन्ता मास्तु, अहम् अष्टाध्यायी मध्ये एव दर्शयिष्यामि। एकनिमिषम्। तत्र धातुपाठौ गत्वा add filters मध्ये चुरादिगणः, तदनन्तरं उपधावर्णः ऋकारान्तः अस्ति चेत्
किं भवति इति तदपि अत्र फिल्टर् कृत्वा वयं आम् तत्र सन्ति किल सर्वे अपि अत्र ऋकारान्त धातौ 19 धातवः तत्र 19 धातवः सन्ति प्रसिद्धधातुः न आवश्यकम् इत्येव अहं दर्शयिष्यामि नो चेत् प्रसिद्धधातु नास्ति किमपि नास्ति एव प्रसिद्धधातु इति अस्तु अत्र पश्यतु पृत् इति धातुः अस्ति चेत् तत्र पर्तयति इति अर् आदेशः भवति अतः पर्तयति ओके सो तत्र दीर्घ सर्वेषु धातुषु तादृशम् अर् एव आदेशः भवति ऋकारान्तस्य किन्तु मृज् धातुः इस् अ स्पेशल् धातुः अतः एव तत्र मृज् मार्ज् इति भवति मर्जयति इति न भवति मार्जयति इति भवति ओके किन्तु अन्येषु धातुषु सर्वेषु एतदपि किञ्चित् विशिष्टधातुः अस्तु किन्तु सामान्यतया वयं पश्यामः चेत् तत्र वर्तति वर्तयति एतादृशम् अर् एव तत्र सन्ति अतः स्मरन्तु केवलं मृज् धातुः विशिष्टधातुः वृत् वृद् एतेषु सर्वेषु अपि अर् एव आदेशः भवति केवलं मृज् धातौ आर् इति आदेशः भवति अतः मृज् धातुः विशिष्टधातुः इति स्मरन्तु चुरादिगणे अर्थः कः मार्जयति क्लीनिंग महोदय क्लीन् ओके गृहिणी मार्जयति गृहं मार्जयति इत्युक्ते होम मेकर इज क्लीनिंग द हाउस इत्यर्थः अतः ये सर्वे क्षल् तड् पल् तत्र उपधावर्णः अकारः अतः तस्य वृद्धिः भवति मृज् धातुः तत्रापि वृद्धिः भवति ऋकारः धातुः किन्तु अर् इति न आदेशः आर् इति आदेशः भवति अन्यत् सूत्रमस्ति इति कारणेन किन्तु अन्येषु चुर् तत्र गुणकार्यं भवति यथा चुर् चोरयति तुल् तोलयति तादृशम् तावदेव अथवा चुरादिगणे ये सर्वे प्रसिद्धधातवः ये सर्वे अपि अकारान्तधातवः एव प्रसिद्धः बहवः सन्ति तत्र उकारान्तधातौ उकारो पदः तत्र केवलं चुर् तुल् दुल् ये त्रयः एव प्रसिद्धधातवः अस्तु इदानीम् अभ्यासं कुर्मः वा आदौ गणः तस्य विकरणप्रत्ययः कः इति अस्तु महोदय तत्र स्पष्टं भवति चेत् अन्ये सर्वे किञ्चित् सरलः भवति अतः गणः तस्य विकरणप्रत्ययः कः भवती वदति वा दिवादिगणस्य विकरणप्रत्ययः कः इति मूलरूपं स्य विकरणप्रत्ययः श्रूयमाणरूपं यकारः श्यन् तदनन्तरं तस्य विकरणप्रत्ययः यकारः and then the dvit for the ika for the there is for the ika if the dhatu has hrasva ikarah that dirgha parimanam bhavati ह्रस्व इकारः न दिवादिगणे गुणकार्यं न भवति किन्तु दिवादिगणे तत्र वकारः हलन्तधातौ वकारः रकारः राइट अन्ते वकारः नो चेत् रकारः रेपः अस्ति चेत् तेषां दीर्घं भवति ओके ओके जगत् महोदय अस्ति वा जगत् महोदय अस्ति वा भवती एव वदतु सः नास्ति इति मन्ये न जानामि अदादिगणस्य शप् इस् द मूलरूपं विकरणप्रत्ययः परन्तु
तद् लोपः भवति सो तत्र श्रूयमाणः प्रत्ययः नास्ति विकरणप्रत्ययः अतः नास्ति शप् इत्यस्य लोपः भवति इति कारणेन विकरणप्रत्ययः एव नास्ति जगत् महोदय अस्ति वा अस्तु भवती एव वदतु द्वादिगणस्य शप् शप् इति मूलरूपं श्रूयमाणप्रत्ययः अकारः अस्तु सम्यक् रुदादिगण is God it's akarah parantu that nakarah tad madhye bhavati dhatoh madhye swarat parah bhavati अन्तिमस्वरात् परः भवति अन्तिमस्वरात् रुदादिगणे सर्वेषु धातुषु एकः स्वरः एव अस्ति धातुषु किन्तु तस्य नियमः तादृशम् एव इति स्मरन्तु अन्तिमस्वरात् परः अन्तिमस्वरात् परः नकारस्य आगमः भवति किमर्थं चेत् विकरणप्रत्ययस्य मूलरूपं श्नम् नम् इत्युक्ते नकारस्य आगमः अत्र अन्ते मकारः अस्ति इति कारणेन मध्ये अन्तिमस्वरात् अनन्तरं भवति मित् इति कारणेन अन्तिमस्वरात् अनन्तरं भवति इति अर्थः अतः नकारस्य आगमः अन्तिमस्वरात् परः अनन्तरं भवति अतः एव रुद् रुणद् इति भवति धातुः रुणद् चिद् चिनद् चिद् धातुः चिनद् बिद् धातुः बिनद् तादृशं नकारस्य आगमः अन्तिमस्वरात् अनन्तरं धातुः भवति स्वादिगणः पञ्चमगणः that's not shnu no is it shnu shnu eva so nu is the vikarana pratyayah and then the pratyayasya gunakaryam bhavati उदाहरणार्थं शक् नूति तदनन्तरं नु इत्यस्य गुणकार्यं भवति अतः विकरणप्रत्ययस्य गुणकार्यं भवति इति कारणे नो भवति अतः शक् नोति शक्नोति इति भवति only for certain dhatus अत्र अजन्त धातौ स्वादिगणे अजन्त धातौ तत् रूपद्वयं भवति उत्तमपुरुषे एक द्विवचने बहुवचने किन्तु हलन्त धातौ एकमेव रूपं भवति यथा शक्नोति तस्य उत्तमपुरुष द्विवचनं बहुवचनं शक्नुवः शक्नुमः इति भवति चुरादि अय इति विकरणप्रत्ययः शप् अपि च नो ऐ प्लस् विकरणप्रत्ययः निच् योगः शप् निच् योगः सो निच् प्रत्ययः इकारः इकारस्य गुणः भवति तत्रापि प्रत्ययस्य गुणकार्यं भवति अतः इ ये इति भवति तदनन्तरं ये तत्र सन्धिः भवति अतः निच् योगः शप् इत्युक्ते इ योगः अ इ स्थाने ए स्थाने ऐ योगः अ अय इति भवति अतः चुरादिगणस्य विकरणप्रत्ययः अय सोपानि तत्र सुदादिगणस्य सुदादि सिक्स्थ गण so akara shan iti mularupa shan सन् इति धातुः अस्ति किन्तु श्रूयमाण प्रत्ययः अकारः
अत्र धातुः तुदेव अस्ति किल तुदादिः धातु सो तुदादि तुद् इति धातुः भवति तुद् योगः अयोगः इति तुदति इति भवति तस्य विकरणप्रत्ययः अकारः बादिगणस्य विकरणप्रत्यये अकारः किन्तु बादिगणे गुणकार्यं भवति तुदादिगणे न भवति तृतीयगणः सो विकरणप्रत्ययः नास्ति विकरणप्रत्ययः नास्ति I mean शप् प्रत्ययः अस्ति बदಲು लोपः भवति अत्र श्लौ इति भवति इत्यनेन द्वित्वं भवति किन्तु विकरणप्रत्ययः इत्युक्ते किमपि नास्ति एव अदादिगणे अपि नास्ति जुहोत्यादिगणे अपि नास्ति तनादिगणस्य विकरणप्रत्ययः तनादि इस् उ उ अतः उ अत्र स्वादिगणः तनादिगणः वयं पश्यामः चेत् स्वादिगणे यथा नु इत्यस्य विकरणप्रत्ययस्य गुणकार्यं भवति नो इति तादृशं तनादिगणे अपि उ इत्यस्य गुणकार्यं ओ इति भवति तनादिगणे केवलं 10 धातवः एव सन्ति एकः एव अजन्तधातुः कृ धातुः करोति हलन्तधातौ नवधातौ अपि नकारः अन्ते भवति धातुषु सर्वेषु धातुषु नकारः अन्ते भवति नवधातुषु अपि तदनन्तरं तत्र उकारस्य गुणकार्यम् ओकारः इति सर्वेषु धातुषु अपि भवति तत्र अतः रूपद्वयं भवति रूपद्वयम् उत्तमपुरुषद्विवचने ब्रह्मः will be created because the nu and then अन्ते उ श्रूयते किल नु अपि नो but धातोः अन्ते नकारः भवति उ इति विकरणप्रत्ययः so श्रूयमाणः शब्दः is nu so then between swadi and this becomes a little confusing but since there are only 10 dhatus it is easy to remember tatra तनादिगणे केवलं 10 धातवः एव तत्रापि एकः धातुः केवलं कृ धातुः अदन्तधातौ हलन्तधातौ एव 9 धातवः सन्ति यथा तन् सन् मन् तादृशन् क्षिन् ये सर्वे अपि नकारः एव भवति तेषु सर्वेषु अपि स्वीकरणं सुलभमेव तत्र मन्ये अतः instead of remembering स्वादिगण धातवः it is better to remember तनादिगण धातवः अस्तु अस्तु क्रयादि न शृणु क्रयादि is like क्रीणाति क्रीणाति then it becomes अत्र रेपः अस्ति क्री धातौ रेपः अस्ति इति कारणेन नत्वं भवति अतः न इति भवति क्रीणाति इति भवति तादृशमेव ग्रह् धातुः अपि गृह्णाति इति तत्रापि नत्वं भूत्वा गृह्णाति इति भवति न्या धातुः जानाति एतादृशं भवति क्रयादिगणे न धातुः न विकरणप्रत्ययः अस्तु इदानीं भवती वदति वा अन्ये nobody else is there धावति जगत् महोदय अस्ति वा सः message he sent a message on the chat मध्ये अस्ति एवं वा chat मध्ये some message he sent अस्तु I think he logged in but I think
ओके अस्तु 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 चिन्ता मास्तु अहं न दृष्टवती अहं चिन्तितवती मधुमती महोदय एव सन्देशं प्रेषितवती इति अस्तु ओके नम् इस् नमति धन्यवादः महोदय नम् नमति भू भवति गुणकार्यं भवति तस्मात् भू इति भव देन् भवति सन्धिकार्यम् अपि भवति गुणकार्यं सन्धिकार्यं द्वयमपि भवति भू भो भव ओके मुद् मोद् गुणकार्यं भवति मुद् मोद् मोदति मोदते आत्मनेपदी रूपं मुद् मोदति मोदति नो न न मुद् मोदति एव परस्मैपदी एव ओके परस्मैपदी धातुः एव क्रीड क्रीडति तर्ज तर्ज तर्जति तर्ज भवादिगण तर्जति तर्जयति अपि चुरादिगणे अस्ति चुरादिगणे तर्जयति इति भवति किन्तु तर्ज धातुः वस्तुतः भ्वादिगणस्य धातुः ओके तर्जति तर्जते और तर्जति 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 अर्थः threatening oh okay can say anything na it's like not giving like a warning astu see रघुवंशे शूर्पणखा सीतां दृष्ट्वा तर्जति इति अहं पठितवती अस्तु अस्तु नी नयति सन्धिकार्यम् इति कारणात् गुणकार्यं सन्धिकार्यं द्वयमपि भवति नी ने नयति ओके अस्तु गै गायति गै गायति गायति सो तत्र सन्धिकार्यमेव केवलं सन्धिकार्यं गुणकार्यं नास्ति यजन्तधातौ सन्धिकार्यमेव गुणकार्यं नास्ति अतः एतादृशं स्मरन्तु वादिगणे अजन्तधातौ ह्रस्वैकारः दीर्घ इकारः ह्रस्व उकारः दीर्घ उकारः ह्रस्व ऋकारः दीर्घ ऋकारः सर्वेषु अपि गुणकार्यं भवति एव किन्तु इ इ उ उ तेषु गुणकार्यमपि भवति सन्धिकार्यमपि भवति ऋ ऋ तत्र केवलं गुणकार्यं भवति तदनन्तरं यजन्तधातौ केवलं सन्धिकार्यं भवति गुणकार्यं नास्ति अस्तु that's a nice distinction I mean to remember तदनन्तरं हलन्तधातौ उपधावर्णः केवलं ह्रस्व इकारः ह्रस्व उकारः ह्रस्व ऋकारः अस्ति चेत् तत्रापि गुणकार्यं भवति केवलं गुणकार्यं सन्धिकार्यस्य अवकाशः एव तत्र नास्ति अस्तु बादिगणे तावदेव एकमपि अस्ति धात्वादेशः आकारान्तधातु पिबति पिबति so the tr tarati तरति okay so it's like a stha tishtati there's a dhatoho धात्वादेश ग्रा जिग्रति इमा दमति ता तिष्ठति तावदेव आकारान्तधातु तदनन्तरं दृश् अस्ति दा अपि अस्ति न दा यच्छति आकारान्तधातुः किन्तु दृश् धातुः आकारान्तः नास्ति किन्तु तत्रापि धात्वादेशः भवति एव दृश् पश्यति अहं धातु दातुं दृश्यामि चेत् लट्लकाररूपं स्मरामि परन्तु नियमाः न स्मरामि एकवारं द्विवारम् अनन्तरं स्मर्तुं शक्नुमः अतः okay tudadi is
षष्ठमगणः सो बादि गुणकार्यं भवति तुदादिगणे गुणकार्यं न भवति भवति ओके विकरणप्रत्ययः अकारः एव बादिगणे अपि अकारः एव तुदादिगणे अपि अकारः एव किन्तु भेदः कार्यस्य विषये एव भवति क्षिपति अत्र क्षि क्षे इति न भवति किमर्थं चेत् गुणकार्यं नास्ति इति कारणेन तत्र विकरणप्रत्ययस्य मूलरूपं शप् नास्ति केवलं शकारः अतः गुणकार्यं न भवति तुदादिगणे सृज् सृजति सृजति स्फुरति स्पृशति लिखति नुदति कृषति कृषति बादिगणे भवति चेत् then it will be कर्षति कर्षति अतः अत्र कर्षति इति अस्ति चेत् द्वादिगणस्य क्रियापदं कृषति इत्युक्ते तुदादिगणस्य क्रियापदम् अर्थे भेदः नास्ति एव द्वयमपि तत्र फार्मिङ्ग् कल्टिवेटिङ्ग् इत्येव अर्थः so but कर्षयति will be a derived dhatu nich प्रयोगः आम् सत्यम् okay मृजति विशेषधातुः तुदादिगणे विशेषधातुः तुदादिगणस्य विशेषधातुः अतः म्रियते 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 इति से म्रियते मरणं यकारः कस्मात् आदेशः तत्र म्रिय तत् विशेषधातुः सोपानः सूत्रः अस्ति मृति तत्र केचन केचनानि सोपानानि तत्र भवति एव मम नेट्वर्क् अपि किञ्चित् मन्दम् अस्ति एकनिमिषम् मृ तत्र शकारः तादृशमेव भवति किन्तु अन्यत् सूत्रमस्ति अतः म्रि इति भवति तदनन्तरम् अन्यत् सूत्रमस्ति तस्य कारणेन तत्र यकारस्य आगमः अपि अस्ति अतः सन्धिकार्यं नास्ति सूत्रस्य कारणेन सूत्रद्वयस्य कारणेन म्रि इति भवति अतः मृ इति विशिष्टधातुः इति स्मरन्तु अतः मृ तत्र म्रियति इति न भवति म्रियते तादृशं भवति गीतायाः श्लोकः न म्रियते प्रसिद्धधातुः अतः मृ धातुः म्रियते इति स्मरन्तु विशति मिलति मिलति अतः तत्र गुणकार्यं नास्ति इति कारणेन क्षि एव सृ एव तदनन्तरं नु एव भवति उ एव भवति केवलं मृ धातौ सूत्रद्वयस्य कारणेन म्रियते इति अन्ये सर्वे अपि सामान्यतया यथा वयं विकरणप्रत्यय तिङ् प्रत्यय योजयित्वा रूपं सिद्ध्यति तादृशमेव अन्येषु धातुषु सिद्ध्यन्ति किन्तु मृ धातुः एव किञ्चित् विशिष्टधातुः अतः म्रियते तत् स्मरणीयं आम् दिवादिगणे क्रुध्यति
नृत्यति तत्र गुणकार्यं नास्ति दिवादिगणे अतः केवलं धातुः योगः विकरणप्रत्ययः यकारः तिङ् प्रत्ययः ति विशिष्टधातुः सन्ति siv becomes sivyati शिव that is the vakaranta dhatu ante vakarah asti tasmat c e becomes e dirgha satyam samyak nashyati snihyati सम्यक् युध्यति न युध्यते आत्मनेपदी रूपं युद्ध धातुः युध्यते कुप्यति क्रुध्यति कुप्यति सर्वम् अर्थे समानमेव to get angry बुद्ध्य आत्मनेपदी एव यथा युद्ध तादृशं बुध्यते ओके किन्तु क्रुद्ध क्रुध्यति नाट् यु कान्ट् से आल् दकार किमर्थं चेत् अत्र पश्यतु क्रुद्ध क्रुध्यति एव किन्तु युद्ध बुद्ध द्वयमपि अत्र आत्मनेपदी रूपम् इति स्मरन्तु युद्ध बुद्ध किन्तु क्रुद्ध इस् परस्मैपदी अतः क्रुध्यति एव विद्यते खिद्यते तदपि आत्मनेपदी रूपमेव अतः चत्वारः युद्ध बुद्ध तादृशं विद् किद् आल् बट् तावर्गीयवर्णः एव दकार धकार किन्तु केवलं क्रुद्ध क्रुध्यति इति स्मरन्तु बुद्ध युद् विद् किद् See, you know, now I will remember this. I will remember. I hope. So, Churadi, Dashamaganaha, Shap, no, Nich Yoga, Shap Pratyaya. So, okay. So, Vikrana Pratyaya, Kim Bhavati? Aya. Third, the hrasva akarah धातोः आदे भवति तद् दीर्घः भवति उपधावर्णः अकारः अतः तस्य वृद्धिः भवति चुरादिगणे अतः तद् ताडयति तुल् तत्र गुणकार्यं भवति सो धातोः विषये सो तोलयति सम्यक् तुल् तोलयति मृज् you just told us about this मृज् मार्जयति विशिष्ट धातु मृज् मार्जयति मार्जयति न मार्जयति इति भवति कथयति पूजयति चालयति सम्यक् चोरयति गुणकार्यस्य कारणेन चोरयति सूचयति पल् पालयति सम्यक् रच् इट्स् नाट् राच रच् इस् रचयति एव रचयति एव अत्र पल् इति अस्ति रच अत्र एव भेदः रच उपधावर्णः अकारः तत्र
तत्र अन्तिमवर्णः अकारः अकारः सो उपधावर्णस्य वृद्धिः एव भवति रचयेत् अस्तु तत्रैव स्थगयामः वा अस्तु महोदय 9:15 अस्तु अहं जुहोत्यादि पाठयितुम् इष्टवती अद्य अपि अहं न कर्तुं शक्तवती पुनरावर्तनं अन्य अभ्यासः अपि अन्ये गणानाम् अभ्यासः अपि सन्ति तत्र वयं केवलं 4 गणस्य अभ्यासमेव कृतवन्तः अन्ये गणानामपि सन्ति तत्र अस्तु अग्रिमवर्गे वयं करिष्यामः ओके ओके अस्तु वदामि किं महोदय मङ्गलश्लोकं वदामि वा वदतु महोदय सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः श्रीगुरुभ्यो नमः हरि ओम् धन्यवादः महोदय धन्यवादः महोदय It's a special class for me. Thank you very much. You took the time. Thank you. चिन्ता मास्तु महोदय धन्यवादः महोदय धन्यवादः